इदं शरीरं कौन्तेय इदं शरीरं कौन्तेय इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते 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 इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते ये तद्यो वेत्ति तं प्राहुः एतद्यो वेत्ति तं प्राहुः एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञ इति तद्विदः ये तद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः ओके नेक्स्ट पद्म क्षेत्रज्ञं चापि मां विद्धि क्षेत्रज्ञं चापि मां विद्धि क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत सर्वक्षेत्रेषु भारत सर्वक्षेत्रेषु भारत सॉरी क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानम् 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 यत् यत्तज्ज्ञानं मतं मम यत्तज्ज्ञानं मतं मम यत्तज्ज्ञानं मतं मम क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम ओके नेक्स्ट उमा मैम तत्क्षेत्रं यच्च यादृक् तत्क्षेत्रं यच्च यादृक् च तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् यद्विकारि यतश्च यत् यद्विकारि यतश्च यत् तत्क्षेत्रं यच्च यादृक् यद्विकारि यतश्च यत् तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च स च यो यत्प्रभावश्च स च यो यत्प्रभावश्च तत्समासेन मे शृणु तत्समासेन मे शृणु तत्समासेन मे शृणु
स च यो यत्प्रभावश्च तत्समासेन मे शृणु स च यो यत्प्रभावश्च तत्समासेन मे शृणु स च यो यत्प्रभावश्च तत्समासेन मे शृणु Okay, next Deepak. Madam, Rishibhir. was my Yes, sound okay? yes, yes. Because You yesterday, sound actually little different. Yeah, yeah, I thought it's not you, somebody else. Yeah. no, because of yesterday's treatment, na, Oh, I'm okay. not No able to. problem, ma'am. No It's problem. yeah, so You are sounding clear enough. Yeah. Okay, because no I'm not problem. able to open my mouth Yeah, fully, and ma'am. which So, normally I do. yeah, you still made it to the class. Great. Yeah, yesterday Deepak. I missed. No. Yeah, ma'am. And you are sounding okay. Perfect. Yeah. Yeah, but I would like to read the 12th chapter with you. That is Bhakti Yoga Okay, ma'am. Sure. at your Uh, free time. Yeah, yeah, let's. sure. We'll do that. Thank you. Deepak. Yeah. Okay, Deepak is now. Jyoti, ma'am. Rishibhir, we have to do this, right, ma'am? Rishibhir. Yeah. ऋषिभिर् बहुधा गीतम् ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् विविधैः इफ मैम विविधैः विविधैः पृथक् विविधैः पृथक् हाँ ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव sorry ब्रह्मसूत्रपदैश्चैव ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः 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 ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः Okay, no, Padma, sorry. Yeah. महाभूतान्यहङ्कारः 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 बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशौकञ्च this what is there in your book dashau or dashe दशौ मैम dashau Dashai. okay. दशै टू टाइप दशै दशै Dashaikam. दशैकञ्च dashai or dashau दशै Dashai. दशै dashe दश एकम् I think दशैकम् what is dashai because दश they दश and एकम् two, दश no, एकम् what I meant दशैकम् was the and one matra is de two matras is dai so how is it in your book दशै दशैकम् no shai how is can you tell me how dasa and one line and two lines over top of it
Oh, I don't know, ma'am, because I have two books and both are different. In one book I have Dashau, in another book I have Dashe. Now you are giving me the third variant. I don't know. Dashai. Dashai. Yeah. Okay, I don't know. I'm going to say however it is there in my book. Okay, Indriyani Dashau Kancha, or if I will go with the majority, Dashai, ma'am, in your book, Dashai. Indriyani Dashai Kancha. इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः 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 इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः ओके नेक्स्ट उमा मैम इच्छा द्वेष सुखम दुःखम इच्छा द्वेषः सुखं दुःखम् इच्छा द्वेषः सुखं दुःखम् संघातश्चेतना धृतिः संघातश्चेतना धृतिः संघातश्चेतना धृतिः इच्छा द्वेष सुखम दुःखम संघातश्चेतना धृतिः इच्छा द्वेषः सुखं दुःखम् संघातश्चेतना धृतिः इच्छा द्वेषः सुखं दुःखम् संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन सविकारमुदाहृतम् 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 एतत् क्षेत्रं समासेन सविकारमुदाहृतम् एतत् क्षेत्रं समासेन सविकारमुदाहृतम् एतत् क्षेत्रं समासेन सविकारमुदाहृतम् Okay. Deepak, you want to chant or? Okay, next question. Jyoti ma'am. Ma'am, that just the previous one where you said Dashaikam, it's Dasha Aikam. In the transliteration, it's given as Dasha and Ekam, which means 10 and 1, which is 11. The senses 10 and 1 are 11 senses. Yeah, that's what it's written, ma'am. Okay. Okay. Thank you, ma'am. Thank you. Yeah. Makes sense. Yeah, I'll change it to Dashaikam. Yeah, thank you, ma'am. Your turn, ma'am. Yeah. Amanitvamadambhitvam. Amanitvam adambhitvam. Amanitvam adambhitvam. Ahimsa, hold the ik. Ahimsa kshantirarjavam. Ahimsa kshantirarjavam. Ahimsa kshantirarjavam. Amanitvamadambhitvam. Ahimsa kshantirarjavam. Amanitvam adambhitvam. Ahimsa kshantirarjavam. Amanitvam adambhitvam. Ahimsa kshantirarjavam. Acharyopasanan shaucham. Acharyopasanam shaucham. Acharyopasanam shaucham. Sthairyam vinigraha. Sthairyam atma vinigraha.
स्थैर्यमात्मविनिग्रहः आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः नेक्स्ट पद्मा इन्द्रियार्थेषु वैराग्यम् Padma, not able to, your voice is too feeble, not able to hear you. Or it could be an issue on my side, don't know. Can others hear me well? We can, but I couldn't hear Yes. Padma now. Padma, right? Okay, thank you. Okay, thank you. Ma'am, now ma'am, is it okay? Better, yeah. इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च अनहङ्कार एव च अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् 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 जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् ओके उमा असक्तिरनभिष्वङ्गः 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 पुत्रदारगृहादिषु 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 असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् नित्यं च समचित्तत्वम् नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु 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 नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु नेक्स्ट ज्योतिमा मयि चानन्ययोगेन मयि चानन्ययोगेन मयि चानन्ययोगेन भक्तिरव्यभिचारिणी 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 मयि चानन्ययोगेन भक्तिरव्यभिचारिणी
मयि चानन्ययोगेन भक्तिरव्यभिचारिणी मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वं विविक्तदेशसेवित्वं विविक्तदेशसेवित्वम् अरतिर्जनसंसदि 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 विविक्तदेशसेवित्वम् अरतिर्जनसंसदि विविक्तदेशसेवित्वम् अरतिर्जनसंसदि विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् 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 तत्त्वज्ञानार्थदर्शनम् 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 अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् आध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् एतज्ज्ञानमिति प्रोक्तम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यततोऽन्यथा एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ओके नेक्स्ट ज्ञेयं यत्तत् प्रवक्ष्यामि ज्ञेयं यत्तत् प्रवक्ष्यामि ज्ञेयं यत्तत् Hello? Okay, ma'am. Now I can hear. We Should lost I you repeat? for some time. I lost you for some time. Okay. Yeah. Okay. Should I repeat the line? We'll anyway repeat it. Okay. Yajñātvāmritamashnuते. यज्ञात्वामृतमश्नुते यज्ञात्वामृतमश्नुते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते. ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते. न सत्तन्नासदुच्यते न सत्तन्नासदुच्यते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते. अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते Tannasa, ma'am. Two nas are there, no? First, हाँ, you have to linger.
Like how Sat we are holding, likewise in first na we have to hold. Na Sat Tannasa Duchyate. Okay. Anadimat param brahma na sattannasa duchyate. Next. Was it better? Yeah, it was correct. Okay. Next. Sarvatah Panipadantat. Sarvatah Panipadam tat. Sarvatah Panipadam tat. Sarvatokshishiromukam. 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 The to and yes is there, no? So to can be longer. Sarvatokshishiromukam. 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 Sarvatah Panipadantat. Sarvatokshishiromukam. Sarvatah Panipadam tat. Sarvatokshishiromukam. Sarvatah Panipadam tat. Sarvatokshishiromukam. Once again, ma'am, I lost my page. Yeah. Sarvatah Shrutimaloke. Sarvatah Shrutimaloke. Sarvatah Shrutimaloke. Sarvamavritya Tishtati. Sarvamavritya tishtati. Sarvamavritya tishtati. Sarvatah Shrutimaloke. Sarvamavritya Tishtati. Sarvatah Shrutimaloke. Sarvamavritya tishtati. Sarvatah Shrutimaloke. Sarvamavritya tishtati. Sarvendriyagunabhasam. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्. सर्वेन्द्रियविवर्जितं सर्वेन्द्रियविवर्जितं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव. असक्तं सर्वभृच्छैव असक्तं सर्वभृच्छैव. One second. निर्गुणं गुणभोक्तृ च. निर्गुणं गुणभोक्तृ च निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च. असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च. बहिरन्तश्च भूतानां. बहिरन्तश्च भूतानां. बहिरन्तश्च भूतानाम्. अचरं चरमेव च. अचरं चरमेव च. अचरं चरमेव च. बहिरन्तश्च भूतानाम् अचरं चरमेव च. बहिरन्तश्च भूतानाम् अचरं चरमेव च. बहिरन्तश्च भूतानाम् अचरं चरमेव च. One second, ma'am. Hello? Yes, ma'am. Yes, one second. Yeah, take your time. Some variation in my book. Yeah, take your time.
What is there in your Sukshmatvat vignyeyam. Tada Vignyeyam. Okay. Okay, I will go with that. Sukshmamatvat tada vigneyam. No, there are no two mas. Sukshmatvat tada vignyeyam. Only one ma? Only one ma. Okay. Sukshmatvat tada vigneyam, is it? Yeah. Okay, Yeah. I'll write it down. Okay. I mean, Okay, I ma'am. hope this is right. We don't know. There are so many versions. Even I don't That's know. right. My It's both books are looking Sukshmatvat. different. Yeah, it's a Sukshmatvat. Mine one, I have like two mas, and in another book it's something totally different. Okay, Sukshmatvat tada vigneyam. Sukshmatvat tada vignyeyam. Sukshmatvat tada vignyeyam. Rastham chantike cha tat. दूरस्थं चान्तिके च तत्. दूरस्थं चान्तिके च तत्. Sukshmatvat tada vigneyam. Durastham chantike cha tat. सूक्ष्मत्वात् तदविज्ञेयं. दूरस्थं चान्तिके च तत्. सूक्ष्मत्वात् तदविज्ञेयं. दूरस्थं चान्तिके च तत्. Next. Avibhaktan cha bhuteshu. अविभक्तं च भूतेषु अविभक्तं च भूतेषु विभक्तमिव च स्थितम्. विभक्तम् इव च स्थितं विभक्तम् इव च स्थितम् अविभक्तं च भूतेषु विभक्तमिव च स्थितम्. अविभक्तं च भूतेषु विभक्तम् इव च स्थितम् अविभक्तं च भूतेषु विभक्तम् इव च स्थितम् भूतभर्तृ च तज्ज्ञेयम्. भूतभर्तृ च तज्ज्ञेयम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च. ग्रसिष्णुप्रभविष्णु च ग्रसिष्णुप्रभविष्णु च भूतभर्तृ च तज्ज्ञेयम्. ग्रसिष्णुप्रभविष्णु च. भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः. ज्योतिषामपि तज्ज्योतिः JYO right na? ज्योतिः Hold the ij, correct. Jyotihi. ज्योतिमा ज्योतिषामपि तज्ज्योतिः correct na? Tamasaf, yeah. One second. One second. Yeah, sorry. Tamasaf paramuchyate. तमसः परमुच्यते तमसः परमुच्यते ज्योतिषामपि तज्ज्योतिः. तमसः परमुच्यते. ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यम्. ज्ञानं ज्ञेयं ज्ञानगम्यं ज्ञानं ज्ञेयं ज्ञानगम्यम्
हृदि सर्वस्य विष्ठितम् हृदि सर्वस्य विष्ठितम् हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानम् इति क्षेत्रं तथा ज्ञानम् इति क्षेत्रं तथा ज्ञानम् What is the next one, ma'am? ज्ञेयं ज्ञेयं चोक्तम्, is it? चोक्तं समासतः Okay. ज्ञेयं चोक्तं समासतः ज्ञेयं चोक्तं समासतः ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तये तद्विज्ञाय मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भावायोपपद्यते मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते Okay, next. प्रकृतिं पुरुषं चैव प्रकृतिं पुरुषं चैव प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विध्यनाधि उभावपि विध्यनादि उभावपि प्रकृतिं पुरुषं चैव विध्यनादि उभावपि प्रकृतिं पुरुषं चैव विध्यनाधि उभावपि प्रकृतिं पुरुषं चैव विध्यनाधि उभावपि विकारांश्च गुणांश्चैव विकारांश्च गुणांश्चैव विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् विद्धि प्रकृतिसम्भवान् विद्धि प्रकृतिसम्भवान् There is no holding, ma'am. No? Prakriti. Okay, ma'am. Prakriti Sambhavan. Okay. No holding, ma'am, here? Only some you have to hold. Sambhavan. That's it. Okay. I will repeat the line. Okay. Vikaramscha gunamschaiva viddhi prakriti sambhavan. विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् Karyakaran only, no, not Karan. Okay. Karyakarana kartritve. कार्यकारण मैडम Karana, is it? For me, Yeah, Karana is it. कार्यकारणकर्तृत्वे Karyakarana is it. Okay. Karyakaranakर्तृत्वे. Karya, ma'am, in my book it is Karana only, ma'am. Two books I In have. my book So it is also, yeah. Karana only. Yeah. Karya Karana Kartritve
कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते हेतुः प्रकृतिरुच्यते हेतुः प्रकृतिरुच्यते कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां पुरुषः सुखदुःखानां पुरुषः सुखदुःखानां sorry I lost 1 second भोक्तृत्वे हेतुरुच्यते भोक्तृत्वे हेतुरुच्यते भोक्तृत्वे हेतुरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि पुरुषः प्रकृतिस्थो हि पुरुषः प्रकृतिस्थो हि भुङ्क्ते hold the ipma भुङ्क्ते प्रकृतिजान् गुणान् भुङ्क्ते प्रकृतिजान् गुणान् भुङ्क्ते प्रकृतिजान् गुणान् पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्घोऽस्य कारणं गुणसङ्गोऽस्य कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु सदसद्यो निजन्मसु सदसद्यो निजन्मसु कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च उपद्रष्टानुमन्ता च उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः भर्ता भोक्ता महेश्वरः भर्ता भोक्ता महेश्वरः उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः परमात्मेति चाप्युक्तः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः देहेऽस्मिन् पुरुषः परः देहेऽस्मिन् पुरुषः परः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः परमात्मेति चाप्युक्तः
देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं य एवं वेत्ति पुरुषं य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह प्रकृतिं च गुणैः सह प्रकृतिं च गुणैः सह य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते न स भूयोऽभिजायते न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति ध्यानेनात्मनि पश्यन्ति ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना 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 ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन अन्ये साङ्ख्येन योगेन अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे कर्मयोगेन चापरे कर्मयोगेन चापरे अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये hold it अन्ये त्वमेवमजानन्तः अन्ये त्वमेवमजानन्तः त्वमेवम् अन्ये त्वमेवम् अजानन्तः अन्ये त्वमेव sorry ma'am अन्ये त्वमेवमजानन्तः अन्ये त्वमेवमजानन्तः you're saying त्वमेव अन्ये त्वमेवम् okay we'll repeat anyways we'll repeat it श्रुत्वान्येभ्य उपासते श्रुत्वान्येभ्य उपासते श्रुत्वान्येभ्य उपासते अन्ये त्वमेवमजानन्तः श्रुत्वान्येभ्य उपासते अन्ये त्वमेवमजानन्तः श्रुत्वान्येभ्य उपासते अन्ये त्वमेवमजानन्तः श्रुत्वान्येभ्य उपासते
what is the next word in your script? Ma? Tepi chati tarantya eva. Tarantyeva. Okay. Tepi chati tarantyeva. Tepi chati tarantyeva. Tepi chati tarantyeva. Mrityum shruti parayanaha. Mrityum shruti parayanaha. Mrityum shruti parayanaha. Okay. Should we stop or continue? We'll stop. We'll stop, ma'am. Okay. We'll stop, ma'am. Stop here, and if we can do one chapter a session, then we'll be able to, like, we're left with hardly 5 more, right? 5 chapters, yes, ma'am. Okay, we'll try to complete it by next month. We'll try. Okay, ma'am. Okay, ma'am. We have like only 8 sessions, right? Yeah. We'll try. Okay. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि. Thank you, ma'am. Thank you, ma'am. See you next. Bye. Thank you.